पितृसूक्तम् इदं पितृभ्यो नमो अस्त्वद्य ये पूर्वासो य उपरासयियुः ये पार्थिवे रजस्य निषत्ता ये वानूनं सुव्रजनासु भिक्षु उदीरतामवर उत्परास उन्मध्यमा पितराः सौम्ययास असुम्ययीयुरवृकायितज्ञास्तेनो अवन्तु पितरो हवेषु आहं पितॄन् सविदत्रामवित्सि न पातं च विक्रमणं च विष्णो वर्हिष्यदो ये स्वधया सुतस्य भजन्त पित्वस्त इहागमिष्ठ वर्हिष्यदः पितरा उत्तर्वागिमा वो हव्याचक्रिमाजुषध्वम् त आगता वसाशन्तमेनाथ नः संयोरपो दधात् उपहूता पितरः सौम्ययासो वर्हिष्येषु निधषु प्रियेषु ता आगमन्तु ता इह श्रुवन्त्वधि ब्रुवन्तु ते अवन्तु अस्मान् इदं पितृभ्यो नमो अस्त्वद्य